श्रीकनकारस्तोत्रम् वन्दे वन्दारु मन्दारमिन्दिरानन्द कन्दलम् सिन्धुराननम् अङ्गम् हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणम् तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल मुग्धा मुहर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सामे श्रियम् तिसतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि ईषन्निषीदतु मैक्षणमीक्षणार्थम् आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाम्बुदालिललितोरसि कैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्त जगताम् महनीय भद्रा निमेदि सतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितश्रित कौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला हतु मे कमलालयाः प्राप्तम् पदम् प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाथिनि मन्मथेन मय्यापतेत्तदिहमन्थरमीक्षणार्थम् मन्दालसञ्चमकरालय कन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुदाराम् अस्मिन्न किञ्चन विहङ्गसि सौविशन्नि दुष्कर्मघर्ममपनीयशिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि ययादयाध्र दृष्ट्या त्रिविष्टपपदम् सुलभम् भजन्ते दृष्टिप्रहुष्टकमलोदर दीप्तिरिष्टाम् पुष्टिम् कृशिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति साकम्बरीतिशिशेखरवल्लभेति सृष्टिस्तिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्त्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालीकनिभाननायै नमोस्तु दुग्धो धिजन्मभूम्यै नमोस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सारङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णो लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्करानि च साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरितो धरनोद्यतानि माेव मातरणि सम्कलयन्तु नान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वाम् मुरारिहृदयेश्वरीम् भजे सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् दिग्गस्तिभिः कनककुम्भमुखावत्सृष्टा स्वर्वाहिनी विमलचारुचलप्लुताङ्गीम् प्रातर्नमामि च गताम् जननीम् अशेष लोकादिनाथ गृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानाम् प्रथमम् पात्रम् अकृत्रिमम् दयाः स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रयीमयीम् त्रिभुवनमातरम् रमाम् गुणाधिका भाग्यभाजिनो। भवन्ति ते भुवि बुधभाविताशयाः बिल्वाटवीमज्जलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरुहपाणिपद्माम् सुवर्णवर्णाम् प्रणमामि लक्ष्मीम् कमलासनपानिनाललाटे लिखिताम् अक्षरपङ्क्तिमस्य जन्तोः परिमार्जय माथ अङ्ग्रिनाथे धनिकद्वारनिवास अम्भोरुहम् जन्मगृहम् भवत्याः वक्षस्थलं भर्तृगृहम् मुरारेः कारुण्यथ कल्पय पद्मवासे लीलागृहम् मे हृदयारविन्दम् सुवर्णधारास्तोत्रम् यः शङ्कराचार्यनिर्मितम् त्रिसन्ध्यम् यः पठेन्नित्यम् सकुबेर समो भवेत्